प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यमायुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्धकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्धः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्याद्धिलभते विद्यां धनाद्धिलभते धनं पुत्राद्धिलभते पुत्रान् मोक्षाद्धिलभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मिषै फलं लभते संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यः च लिखित्वा समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः।